ॐ अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वास ऋषिः, अनुष्टुप् छन्दः, त्र्यम्बकरुद्रो देवता, ह्रां बीजं, श्रीं शक्तिः, ह्रीं कीलकं, मम मनसो अभीष्टसिद्ध्यर्थे जपे विनियोगः। ह्रमित्यादि षड्बीजैः षडङ्गन्यासः। ध्यानम्। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दूर्वास उवाच प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुम्। रुद्रवर्म प्रवक्ष्यामि अङ्गं प्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा। रुद्रो मे चाग्रथा पातु पातु पार्श्वौ हरस्तदा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदाशिवः वागीशः पातु मे जिह्वं ओष्ठौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहूं शैव पिनाकधृत् हृदयं मे महादेवः ईश्वरो व्यात्स्तनान्तरम् नाभिं कटिं च वृक्षश्च पातु सर्वं उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वरं रक्षतु सर्वेशो गात्राणि च यथाक्रमम् वज्रशक्तिधरं चैव पाशाङ्कुशधरं तदा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादधकालेषु तुहिनद्रुमकण्टके निर्मनुष्ये असमे मार्गे त्राहि मां वृषभध्वज। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरन्तक। पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सल। त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यदा सदा। ज्वरभयं छिन्दी सर्वज्वरभयं छिन्दी ग्रहभयं छिन्दी सर्वशत्रुनिवर्। भक्त्यापि सर्वव्याधिनिवारणम्। रुद्रलोकं स गच्छति रुद्रलोकं स गच्छतोऽन्यम इति स्कन्दपुराणे दुर्वासप्रोक्तं श्रीरुद्रकवचम्।